श्रीगुरुभ्यो नमः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। तर्कभाषायाम् इदानीं पञ्चमकक्ष्या। अत्र समवायिकारणस्य अवशिष्टविषयः निरूप्यते। इदानीं घटं प्रति तन्तवः समवायिकारणम् इत्युक्तम्। एवमेव घटोपि कदाचित् कारणं भवति। यदि घटरूपं कार्यं चेत् घटरूपस्य कार्यस्य घटः समवायिकारणं तदुक्तं घटश्च स्वगतरूपादेः। यदि घट एव कार्यं भवति तर्हि तदवयवाः समवायिकारणमित्युच्यन्ते। यदि घटरूपं कार्यम् इत्युक्ते घटे रूपमुत्पद्यते तदा घटस्य रूपमेव कार्यं। तस्य किं कारणम् इत्युक्ते घटः कारणं, तद् समवायिकारणम् इति एतावत्पर्यन्तं निरूपितमस्ति। इदानीं तत्र केचन प्रश्नाः वर्तन्ते। ननु यदैव घटादयो जायन्ते तदैव तद्गतरूपादयोऽपि, अतः समानकालीनत्वात् गुणगुणिनोः सव्येतर को विषाणत्वत् कार्यकारणभावः एव नास्ति पौर्वापर्याभावात्। अतः न समवायिकारणं घटादयः स्वगतरूपादीनां कारणविशेषत्वात् समवायिकारणस्य इति एतावान् पर्यन्तो भागः। अत्र अयं प्रश्नः क्रियते केनचित्। किमिति प्रश्नः कृतः? घटं प्रति तदवयवाः समवायिकारणम् इत्युक्तं। तावत्पर्यन्तं सम्यक् अवगतम्। इदानीं भवन्तः अन्ते वदन्ति घटश्च स्वगतरूपादेः इति। घटोपि समवायिकारणं भवति कस्य? स्वगतरूपं प्रति। इदानीं घटरूपं यदा उत्पद्यते तदा घट एव समवायिकारणम् इत्युच्यते। इत्युक्ते कोऽर्थः? प्रथमं घटो भवति, घटः उत्पद्यते, तदनन्तरं तस्मिन् घटे रूपमुत्पद्यते इति चेत् पूर्ववर्तिनः घटस्य पश्चाद्भाविनः रूपं प्रति, घटरूपं प्रति कारणत्वं स्वीकर्तुं शक्यते। यतः पूर्ववृत्तिकारणं पश्चाद्भावी कार्यम् इति चेत् तत्र कश्चन संशयं प्रकटयति। यदा घटः उत्पद्यते तदैव घटे रूपमपि उत्पद्यते। विना रूपं घटः उत्पद्यते वा? घटः घटरूपम् इति यद् उभयं भवद्भिरुच्यते तदुभयमपि एककाले एव उत्पद्यते। इदं पूर्वम् इदं परम् इति नास्ति। अतः तयोर्मध्ये कार्यकारणभावः वक्तुं न शक्यते। घट अवयवाः घटापेक्षया पूर्ववर्तिनः। अतः तत्र घटे अवयवेषु घटः उत्पद्यते इति कृत्वा घटः पश्चाद्भावी, अवयवाः पूर्वभाविनः इति कृत्वा अवयवानां कारणत्वं सम्भवति। परन्तु घटः घटरूपं प्रति कारणम् इति भवन्तः अन्ते वदन्ति। तत् कथम् इति प्रश्नं करोति। यतः घटेन सह घटरूपमपि उत्पद्यते। घटः घटरूपम् इति उभयमपि एककालोत्पन्नम्। अतः एकं प्रति अन्यत् कारणमिति वक्तुं न शक्यते। वस्तुतः प्रथमं कारणं भवति चेत् अनन्तरम् इदं समवायिकारणम् इति वक्तव्यं। कारणत्वं कथं सिद्ध्यति? इदं पूर्वम् इदं परम् इति चेदेव पूर्ववृत्तिनः परवर्तिनं प्रति कारणत्वं भवति। उभयम् एकदैव उत्पद्यते चेत् कस्य किं कारणं भवति? इदानीं पिता वर्तते, पुत्रः वर्तते। पिता पूर्वम् उत्पद्यते, जायते, तदनन्तरकाले पुत्रः जायते चेत् पुत्रं प्रति पिता कारणमिति वक्तुं शक्यते।
पिता पुत्रः उभावपि एकदैव उत्पद्येते चेत् कस्य कं प्रति कारणत्वं? पितुः पुत्रः कारणं वा पुत्रस्य पिता कारणं वा इति निर्धारितुं न शक्यते। तदेव अत्र संशयत्वेन दर्शयति। किमिति? ननु यदैव घटादयः जायन्ते इत्युक्ते घटोत्पत्तिसमये एव तद्गतरूपादयोऽपि जायन्ते। घटः इदानीम् अवयवेषु उत्पद्यते, इतः पूर्वं घटो नास्ति, इदानीं घटः क्रियते। कुत्र उत्पद्यते? तदवयवेषु उत्पद्यते, मृदादिषु। पटः उत्पद्यते तन्त्वादिषु। तर्हि तत्तत् घटपटादिकार्याणाम् उत्पत्तिसमये एव तद्गतरूपमपि उत्पद्यते। अतः समानकालीनत्वात् गुणगुणिनोः। गुणः इत्युक्ते घटगतरूपं गुणः, गुणि इत्युक्ते रूपवान् घटः गुणि। उभयोः एककाले एव उत्पन्नत्वात्, समानकाले उत्पन्नत्वात्, गोविषाणवत् यदा गौरुत्पद्यते तदा विषाणमपि उत्पद्यते इतिवत् कार्यकारणभावः उभयोः नास्ति। गोः विषाणं कारणं वा विषाणस्य गौः कारणं वा इत्युक्ते नास्ति, उभयम् एकदा जायते। अतः एकदा जायमानयोः उभययोः परस्परं पौर्वापर्यभावो नास्ति इति कृत्वा इदं पूर्वम् इदं परम् इति वक्तुं न शक्यते इति कृत्वा कार्यकारणभावः न स्वीक्रियते। अतः समवायिकारणं घटादयः स्वगतरूपादीनाम् इति वक्तुं न शक्यते। किमर्थमित्युक्ते कारणविशेषत्वात् समवायिकारणस्य। समवायिकारणम् इत्युक्ते किञ्चित् कारणमेव किल, तदपि समवायिकारणे कारणलक्षणमपि अवश्यं स्वीकर्तव्यं। समवायसम्बन्धेन उत्पद्यमानत्वम् इति कृत्वा समवायिकारणत्वमपि वक्तव्यं भवति। अतः कारणम् इत्युक्ते त्रिविधं: समवायिकारणम्, असमवायिकारणं, निमित्तकारणम् इति विभागकरणात् एकैकस्य कारणविशेषत्वं विशिष्टं कारणम् इत्यर्थः। कारणविशेषः इत्युक्ते कारणेषु भेदः, कारणेषु एकः इत्यर्थः। तथा वर्तते इति प्रश्नं करोति। कः प्रश्नः? घटः घटरूपम् उभयमपि एकदा जायते, अतः पौर्वापर्य व्यवहारो नास्ति। यत्र पौर्वापर्य व्यवहारो नास्ति तत्र कार्यकारणभावः स्वीकर्तुं न शक्यते। अतः भवद्भिः घटं प्रति घटः घटरूपं प्रति कारणम् इति कथमुच्यते इति प्रश्नः क्रियते। अत्रोच्यते इति समाधानं। न तावत् गुणगुणिनोः समानकालीनं जन्म। सत्यं भो, गुणः गुणि उभयमपि एककाले एव उत्पद्यते इति नास्ति, तदहमपि अङ्गीकरोमि। किन्तु द्रव्यं निर्गुणमेव प्रथममुत्पद्यते। द्रव्यम् इत्युक्ते घटः निर्गुणमेव गुणरहितमेव प्रथममुत्पद्यते। पश्चात् तत्समवेताः गुणाः उत्पद्यन्ते। घटोत्पत्तेः अनन्तरं घटगतरूपादिकम् उत्पद्यते इति चेत् पूर्वं घटः उत्पद्यते, अनन्तरं तद्गतो गुणः उत्पद्यते रूपम् इति वक्तुं शक्यते। अतः पश्चाद्भाविनः घटरूपस्य पूर्वभावी घटः कारणम् इति स्वीकर्तुं शक्यते। तथा वयं वदामः, पूर्वं घटः निरूप एव उत्पद्यते, गुणी गुणरहित एव उत्पद्यते। अतः द्रव्यं निर्गुणमेव प्रथमक्षणे उत्पद्यते। पश्चात् द्वितीयक्षणात् तत्समवेताः गुणाः घटे समवायसम्बन्धेन उत्पद्यमानाः वर्तमानाः गुणादयः जायन्ते। समानकालीनोत्पत्तौ तु गुणगुणिनोः समान सामग्रिकत्वात्
भेदो न स्यात्। एवं नोच्यते चेत् प्रथमं द्रव्यम् उत्पद्यते गुणरहितम्, अनन्तरं तत्र गुणः रूपम् उत्पद्यते इति नाङ्गीक्रियते चेत् कः क्लेशः इत्युक्ते वदति समानकालीनोत्पत्तौ तु उभयमपि एकदैव उत्पद्यते इति चेत् गुणः गुणी इति उभयं समानकालीनमिति स्वीक्रियते चेत् सामग्री अपि समाना स्यात्। येन अ, येन यया सामग्र्या घटः उत्पद्यते तया सामग्र्या एव घटगतरूपादिकमपि उत्पद्यते इति वक्तव्यं। घटः कथम् उत्पद्यते? मृदा घटः उत्पद्यते, तद्गतरूपं नीलो घटः, रक्तो घटः इत्यादिषु नीलरक्तत्वादि रूपादिकं पुनः मृदा एव जायते वा? एकैव मृत् घटस्यापि कारणं भवति, घटरूपस्यापि कारणं भवति वा? समानसामग्रिकत्वम् अङ्गीकर्तव्यं स्यात्। तर्हि भेदो न स्यात्। अयं घटः, इदं घटरूपम् इति प्रत्येकशः वक्तुं न शक्यते। घट एव घटरूपम् इति वा, घटरूपमेव घटः इति वा वक्तव्यम् आपतेत्। उभयोः भेदो न स्यात्। यतः कारणभेदनियतत्वात् कार्यभेदस्य। इदं कार्यम् अस्मात् कार्यात् भिन्नम् इति वक्तव्यम् इत्युक्ते उभयोर्मध्ये कारणभेदः अवश्यं कर्तव्यः। अस्य कारणमन्यत्, अस्य कार्यस्य कारणमन्यत् इति भिन्नभिन्नकारणत्वस्वीकारे एव कार्यभेदः भवति। इदानीं घटः इति एकं कार्यं, घटे वर्तमानरूपमपि एकं कार्यं। घटः मृदा कारणेन जायते चेत् तेनैव कारणेन घटगतरूपमपि जायते इति वक्तव्यं भवति। यदि घटरूपं घटः उभयम् एकदा उत्पद्यते, अतः घटरूपस्य मृद्रूपं कारणं। यादृशमृत् स्वीक्रियते तादृश घटः उत्पद्यते। श्वेतमृत्तिकया घटः क्रियते चेत् श्वेतो घटः भवति, रक्तमृत्तिकया घटः क्रियते चेत् रक्तघटो भवति। अतः घटं प्रति मृत् कारणं, घटरूपं प्रति मृद्गतरूपं कारणमिति वक्तव्यं, न तु मृदेव कारणम् उभयोः। अतः सामग्रीभेदः अवश्यम् अस्ति इति कृत्वा प्रथमं मृदा घटः जायते, अनन्तरं मृद्गतरूपेण घटगतरूपम् उत्पद्यते। अतः घटगतरूपं घटात् अनन्तरं जायमानम्। अतः घटः पूर्ववर्ती, घटरूपं पश्चाद्वर्ती इति कृत्वा पश्चाद्भाविनः घटरूपस्य पूर्वभावी घटः कारणम्। तद्उद्दिश्य घटश्च स्वगतरूपादेः इत्येवं रीत्या पूर्वम् अस्माभिरुक्तम्। तस्मात् प्रथमक्षणे निर्गुण एव घटः गुणेभ्यः पूर्वभावी भवति। गुणानाम् इति गुणानां समवायि कारणत्वम् इत्यक्तव्यं। तदा गुणानां घटगतरूपादीनां घटः समवायि कारणं भवति। तदा कारणभेदोऽपि अस्ति। एवं कथनात् घटस्य मृत् कारणं घटरूपस्य मृद्गतरूपं कारणम् इति भिन्नभिन्नकारणत्वकथनात् कार्यं घटः घटरूपम् अपि भिन्नं भिन्नम् इति अस्माभिः स्वीक्रियते। घटो हि घटं प्रति न कारणम् एकस्य एव पौर्वापर्याभावात्। घट एव घटं प्रति कारणमिति अस्माभिः वक्तुं शक्यते वा? न। यतः घटः पूर्वभावी, घटोऽपि उत्तरभावी इति वक्तुं न शक्यते। एक एव पूर्वमपि भवति, परमपि भवति, अनन्तरकालेऽपि भवति, पूर्वस्मिन् कालेऽपि भवति इति वक्तुं न शक्यते किल? अतः घटो हि घटं प्रति न कारणम् एकस्यैव पौर्वापर्याभावात्। एक एव पदार्थः पूर्वमपि भवति परमपि भवति इति वक्तुं न शक्यते इति कृत्वा घटं प्रति घट एव कारणमिति न स्वीक्रियते। अतः घटं प्रति अवयवाः कारणं, घटरूपं प्रति घटः कारणम् इति अस्माभिः द्विधा कार्यभेदः अङ्गीकर्तव्य एव। अतः
उभयोः अपि कार्ययोः भिन्न भिन्न कारणानि वर्तन्ते। न हि स एव तमेव प्रतिपूर्वभावी पश्चाद्भावी च। एक एव पिता वर्तते, पिता स्वस्य स्वयं कारणं भवति वा? पिता पितुः कारणं पितामहः, पितामहस्य कारणं प्रपितामहः। एवं रीत्या पौर्वापर्यं भिन्नविषययोः भवति, न तु एकस्यैव पूर्ववृत्तित्वं परवृत्तित्वम् इति उभयमपि भवितुं नार्हति। स्वगुणान् प्रति तु पूर्वभावित्वात् भवति गुणानां समवायी कारणम्। अतः स्वगुणं प्रति स्वं कारणं। घटे रूपं पटे रूपं यथा पटः तद्वत् पटगतरूपम् इति कृत्वा स्वकार्यं प्रति स्वं कारणम्। अतः घटरूपं प्रति घटः कारणं, पटरूपं प्रति पटः कारणम् इत्यादि अवश्यम् अङ्गीकर्तव्यम्। तदपि समवायी कारणं। यतः गुणगुणिनोः समवायात् इति पूर्वम् उक्तम्। इतः पूर्वं घटं प्रति अवयवाः कारणम् इत्युक्ते अवयव अवयविनोः समवायः इति उक्तम्। अवयवेषु मृदवयवेषु घटः समवायसम्बन्धेन वर्तमानं सत् जायते। अतः घटं प्रति अवयवाः समवायी कारणम्। घटः जायते, तदनन्तरं घटे रूपं जायते। अतः घटरूपम् इति कार्यं प्रति घटः कारणं। यतः घटः इति द्रव्यं, घटरूपम् इति गुणः, द्रव्यगुणयोः समवायः सम्बन्धः, गुणगुणिनोः समवायः सम्बन्धः। द्रव्यमित्युक्ते गुणी, रूपमित्युक्ते गुणः, गुणगुणिनोः समवायः सम्बन्धः इति कथनात् कदाचित् अवयवाः समवायिकारणं भवन्ति घटं प्रति, कदाचित् घट एव समवायिकारणं भवति घटरूपं प्रति इति अस्माभिरुक्तम्। एतावत्पर्यन्तम्। अनन्तरम् अन्यः प्रश्नः क्रियते। तदपि वदामः। नन्वेवं सति एवं भवद्भिः उच्यमाने इत्युक्ते घटः घटरूपं प्रति कारणम् इत्युक्ते तद्वक्तव्यमित्युक्ते घटः पूर्वं जायते, तदनन्तरं घटगतरूपं जायते। प्रथमक्षणे घटः निर्गुणो जायते, द्वितीयस्मिन् क्षणे घटगतरूपादिकं जायते इति यदि अस्माभिः उच्यते। नन्वेवं सति प्रथमक्षणे घटो अचाक्षुषः स्यात् अरूपिद्रव्यत्वात् वायुवत्। तर्हि एकं वदामि अहं। प्रथमं घटः उत्पद्यते, तस्मिन् क्षणे घटे रूपं नास्ति इति भवन्तः वदन्ति चेत् घटः रूपरहितद्रव्यं स्यात्। यथा वायुः, वायौ रूपं नास्ति, अतः वायुः चक्षुषा ग्रहीतुं न शक्यते, अचाक्षुषः भवति, वायोः दर्शनं न भवति, यतः वायौ रूपं नास्ति। तद्वत् घटेऽपि प्रथमक्षणे गुणः रूपं नास्ति चेत् घटस्यापि प्रत्यक्षता न भवेत् इति शङ्कां करोति। नन्वेवं सति प्रथमक्षणे घटः अचाक्षुषः स्यात्, यतः अरूपिद्रव्यत्वात्। तस्मिन् समये प्रथमक्षणे उत्पद्यमानावसरे घटे रूपं नास्ति इति कृत्वा अरूपिद्रव्यं स्यात्। यथा वायुः, वायोः रूपं नास्ति, अतः वायुः न दृश्यते, तद्वत् घटोऽपि न दृश्येत इति शङ्कां करोति। तदेव हि द्रव्यं चाक्षुषं यत् महत्त्वे सति उद्भूतरूपवत्। इदं द्रव्यं दृश्यते इत्युक्ते तस्मिन् द्रव्ये महत्त्वं वक्तव्यं। यत्र महत्त्वं भवति तद्दृश्यते। अणवः वर्तन्ते, तत्र महत्त्वं नास्ति, अणुत्वम् अस्ति इति कृत्वा परमाणवः न दृश्यन्ते। परं घटादयः दृश्यन्ते, तादृशे घटादिषु महत्त्वमस्ति। एवं रूपमपि भवति। अतः
यदा रूपं भवति महत्त्वं भवति तदा घटः चाक्षुषो भवति, चक्षुषा गृह्यते। गुणाश्रयो द्रव्यम् इति हि लक्षणम्। ततः पूर्वम् अद्रव्यता च स्यात् गुणाश्रयत्वाभावात्। यदा गुणो न भवति कस्मिंश्चित् द्रव्ये तत् द्रव्यमिति वक्तुमपि न शक्यते। यतः किं घटः द्रव्यम् इति वक्तव्यमित्युक्ते घटे कश्चन गुणः स्यात्। द्रव्यमित्युक्ते गुणाश्रयः द्रव्यम्। यत्र गुणो भवति तत् द्रव्यमिति द्रव्यलक्षणमुच्यते। अत्र प्रथमक्षणे घटः अचाक्षुषः इति कश्चन दोषः, चक्षुषा न गृह्णीयात् इति न दृश्येत इति एकः दोषः, अनन्तरं घटः द्रव्यमेव न भवेत् यतः गुणो नास्ति। गुणरहितं द्रव्यं भवितुं नार्हति। द्रव्यस्य गुणाश्रयत्वात् प्रथमक्षणे घटे रूपं नास्ति, द्वितीयक्षणे रूपादिकमुत्पद्यते इति यदि भवन्तो वदन्ति तदा प्रथमक्षणावसरे घटस्य दर्शनं न स्यात्, घटः द्रव्यमपि न स्यात्। यतः गुणाश्रयो द्रव्यम् इति हि द्रव्यलक्षणम् इति प्रश्नं करोति। यत्र गुणः भवति तदेव द्रव्यम् इति वक्तुं शक्यते इति प्रश्नं कृत्वा तिष्ठति। तस्य समाधानमुच्यते सत्यम्। भो भवता यदुक्तं तत्सर्वं सत्यमेव, परन्तु अत्र अयमंशः प्रत्येकशः वक्तव्यः। प्रथमे क्षणे परमसूक्ष्मो घटः यदि चक्षुषा न गृह्येत तदा का नो हानिः? अयं पृच्छति। सत्यं घटः उत्पद्यते तदा घटे रूपं नोत्पद्यते, अतः घटः रूपरहितः प्रथमक्षणे इत्युक्ते गुणरहितः। तर्हि द्रव्यं न भवति, दर्शनं न भवति इति भवन्तो वदन्ति। अहं पृच्छामि, प्रथमक्षणे घटः न दृश्यते इत्युक्ते भवतः क्लेशः कः? का नो हानिः? तत्र अस्माकं कोऽपि क्लेशः नास्ति। यतः सः परमसूक्ष्मः भवति, परमसूक्ष्मः न गृह्यते। न हि सगुणोत्पत्तिक्षणेऽपि निमेषावसरे घटो गृह्यते। तत्र घटे रूपं भवति इत्युक्ते ये घटेन सह घटरूपमपि उत्पद्यते इति वदन्ति तेषामपि एकस्मिन्नेव क्षणे घटः गृह्यते, घटगतरूपमपि गृह्यते इति वक्तुं शक्यते वा? नास्ति। अतः एकस्मिन् क्षणे घटो गृह्यते, अपरस्मिन् क्षणे घटरूपं गृह्यते। यतः एककाले एकैकमेव गृह्यते इति नियमः। तेन व्यवस्थितमेतत्। निर्गुण एव प्रथमं घटः उत्पद्यते। यदि घटे रूपमपि उत्पद्यते तदापि प्रथमक्षणे घट एव गृह्यते, तदनन्तरक्षणे एव तस्मिन् रूपम् इति। प्रथमं घटः इति ज्ञानम्, अनन्तरं नीलो घटः इति ज्ञानम्। एकवारमेव विशिष्टज्ञानं नोत्पद्यते। अतः अस्माकं प्रथमक्षणे घटः न गृह्यते चेत् द्वितीयक्षणे गृह्यते। क्षणान्तरे कः क्लेशः भवति? यदा मया घटः न गृह्यते इति भवता चिन्त्यते तदा द्वितीयक्षणं भवति, द्वितीयक्षणे घटः गृह्यते एव, यतः रूपमुत्पद्यते तत्र। तदा तस्मिन् तृतीयक्षणे तस्मिन् घटे रूपमपि गृह्यते। अतः क्षणान्तरे घटस्य अदर्शनेऽपि तत्र गुणाभावेऽपि कोऽपि क्लेशो नास्ति। अतः अस्माकमेव पक्षः साधीयान्। इत्युक्ते कः? प्रथमं घटः उत्पद्यते, द्वितीयक्षणे घटे रूपम् उत्पद्यते, अतः द्वितीयक्षणवर्ति घटरूपं प्रति प्रथमक्षणवर्ति घटः कारणम्। न हि सगुणोत्पत्तिक्षणे पक्षेऽपि निमेषावसरे घटो गृह्यते।
एकस्मिन्नेव क्षणे घटः गृह्यते, तेन व्यवस्थितमेतत् निर्गुण एव प्रथमं घटः उत्पद्यते, द्वितीयादिक्षणे तु चक्षुषा गृह्यते इति इति समाधानम्। अनन्तरम् एकः प्रश्नः, न च प्रथमक्षणे गुणाश्रयत्वाभावात् अद्रव्यत्वापत्तिः इति। तर्हि प्रथमक्षणे घटे गुणो नास्ति चेत् यत् गुणवत् तदेव द्रव्यम्, अत्र गुणो नास्ति इति कृत्वा घटस्य द्रव्यत्वं न स्यात् इति शङ्का क्रियते। तर्हि समवायिकारणं द्रव्यमिति द्रव्यलक्षणयोगात्। तर्हि वयं वदामः गुणवत्वं द्रव्यलक्षणम् इति न वदामः, द्रव्यस्य अन्यत् लक्षणं वदामः। समवायिकारणं यद्भवति तदेव द्रव्यलक्षणं। समवायिकारणं द्रव्यं यत् यस्य समवायिकारणं भवति तदेव द्रव्यम् इति द्रव्यलक्षणं वयम् अन्यथा वदामः योग्यतया गुणाश्रयत्वाच्च। अनन्तरं तद् योग्यं भवति चेत्, इन्द्रियग्राह्यं भवति चेत् तत्र गुणः अपि उत्पद्यते, गुणस्य आश्रयमपि भवति द्वितीयक्षणे। तर्हि योग्यता इत्युक्ते का इति चेत् योग्यता च गुण अत्यन्ताभाव अभावः। गुणः नास्ति इति नास्ति चेत् योग्यः भवति। यतः गुणः इत्युक्ते रूपं, यदा रूपं भवति तदैव चक्षुः गृह्णाति, रूपरहितं वस्तु चक्षुषा ग्रहीतुं न शक्यते। अतः द्वितीयक्षणे घटे रूपं भवति, तदा एव घटस्य प्रत्यक्षत्वं। पूर्वक्षणे रूपं नास्ति इति गृह्यते, द्वितीयक्षणे रूपं नास्ति इति नास्ति इति गृह्यते। एवञ्च योग्यता इत्युक्ते गुणस्य अत्यन्ताभाव अभावः इति वयं परिष्कुर्मः इति समवायिकारण विषयः अनेन परिसमाप्यते। एवञ्च घटादिकं कार्यं तदवयवेषु मृदवयवेषु जायते। अतः घटं प्रति मृदादयः समवायिकारणम्। प्रथमं घटो जायते, द्वितीयक्षणे घटे रूपं जायते इति कृत्वा घटरूपं प्रति घटः कारणं, समवायिकारणं। यतः प्रथमक्षणे घटे रूपं नास्ति चेत् न दृश्यते इति दोषोऽपि नास्ति, यतः द्वितीयक्षणे दर्शनात्। तर्हि तत्र द्रव्यत्वं न स्यात् गुणाश्रयत्वाभावात्। इत्युक्ते तस् द्रव्यत्वं नाम समवायिकारणमेव द्रव्यम् इति वयं लक्षणम् अन्यथा वदामः। प्रथमलक्षणं द्रव्यस्य समवायिकारणं द्रव्यं, द्वितीयलक्षणं गुणाश्रयं द्रव्यम् इति निरूपयामः। एवञ्च यद् योग्यं भवति, चक्षुषा यद् गृह्यते तत्र इव योग्यता अस्माभिः स्वीक्रियते। योग्यता इत्युक्ते गुणाभावाभावः। गुणो नास्ति इति यदा न भवति तदा योग्यम् इत्यर्थः। इन्द्रियग्राह्यं यद् इन्द्रियग्राह्यं भवति तत्रैव रूपम् इत्येवं रीत्या समवायिकारणम् एतावता समाप्यते। इतः परम् असमवायिकारणनिरूपणम् इति शम्। श्रीगुरुभ्यो नमः।